कृष्णाय वयं नमः। कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय वासिष्ठाय वयं नमः। सर्वेषां नमस्कारः। वयं भगवद्गीतायां षोडशः अध्याये चतुर्दश श्लोकपर्यन्तं पठितवन्तः। अधुना पञ्चदशः श्लोकः एव पठनीयः इति चिन्तयामि। तत्र कोऽपि भेदः अस्ति चेत् भवन्तः सूचयन्तु। अहं चिन्तयामि तत्रैव वयं स्थगितवन्तः। अधुना पञ्चदशः श्लोकः। श्लोकस्य पठनं कथं करणीयम् इति वयं पश्यामः। आढ्योऽभिजनवानस्मि कोऽन्योऽस्ति सदृशो मया यक्ष्ये दास्यामि मोदिष्य इत्यज्ञानविमोहिताः। आढ्योऽभिजनवानस्मि कोऽन्योऽस्ति सदृशो मया यक्ष्ये दास्यामि मोदिष्य इत्यज्ञानविमोहिताः। भवन्तः अपि पठित्वा पश्यन्तु मया सह। आढ्यो अभि इति अकारस्य अर्ध उच्चारणमस्ति तत्र। आढ्योऽभिजनवानस्मि कोऽन्योऽस्ति सदृशो मया यक्ष्ये दास्यामि मोदिष्य इत्यज्ञानविमोहितः। इत्यज्ञानविमोहिताः। पदच्छेदं कुर्मः। आढ्यः आढ्यः अभिजनवान् तदेव। आढ्योऽभिजनवानस्मि। आढ्यः अभिजनवान् अस्मि। कोऽन्योऽस्ति कः अन्यः अस्ति। सदृशो मया सदृशः मया यक्ष्ये दास्यामि मोदिष्य यक्ष्ये दास्यामि मोदिष्ये इत्यज्ञानविमोहिताः। इति अज्ञानविमोहिताः। पदानि आढ्यः अभिजनवान् अस्मि कः अन्यः अस्ति सदृशः मया यक्ष्ये दास्यामि मोदिष्ये इति अज्ञानविमोहिताः। पदार्थः आढ्यः इत्युक्ते धनवान् अथवा श्रेष्ठः इति। समाजे तादृशस्थाने उपविशति कस्मिन्नपि विषये आढ्यः स्यात् सः धनी इति अत्र अर्थः दत्तः अस्ति। धनवान् धनकारणेन एव किल सर्वत्र तेषां प्रसिद्धिः भवति। तस्मात् स्वयं चिन्तयति। तदेव वयं पुराणे
पुराणेषु वयं पश्यामः हिरण्याक्षः हिरण्यकशिपुः सर्वं सम्पूर्णं धनमेव तेषां नाम्नि अपि धनमेव तेषां किल हिरण्याक्षः तस्य नेत्रं तु हिरण्ये एव अस्ति सर्वदा इत्युक्ते तस्य श्रद्धा तत्रैव अस्ति इति तादृशः जनाः वयं केवलं पुराणे विद्यमानहिरण्याक्षः द्रष्टव्यः इति न अस्मान् परितः प्रथमं वयं द्रष्टुं शक्नुमः स्वस्मिन्नपि वयम् अवलोकनं कर्तुं शक्नुमः अस्माकं हस्ते विद्यमान धनस्य आधारेण वयं कथम् अहं धनवान् अस्मि इति स्वयम् अभिमानेन उपविशन्तः सन्ति इति अस्माभिः चिन्तनीयम् अभिजनवान् बृहत् कुटुम्बयुक्तः द्वितीयं तदेव अस्ति किल अहम् अस्मिन् कुले अस्मिन् कुटुम्बे जन्म प्राप्तवान् भारते केचन वदन्ति खलु अहं गान्धिकुटुम्बे अस्मि इति वदन्ति तत्र अस्ति वा नास्ति वा इति भगवान् एव जानाति तथापि ते वदन्ति अहं गान्धी अस्मि इति नाम्नः पुच्छमिव ते सर्वे स्थापयन्ति किमर्थं कुटुम्बस्य पारम्पर्यम् अहम् अस्मिन् कुटुम्बे जन्म प्राप्तवान् तत्र बन्धबुद्धिरूपेण एव जन्म प्राप्तवान् चेदपि तस्य एक दुरभिमानः भवति अहम् अत्र अस्मि इति तदेव अस्मि कः अन्यः अस्ति सदृशः साम्ययुक्तः मया सदृशः अन्यः कः अस्ति लोके यक्ष्ये पूर्वतन कार्यं चेत् यज्ञं करोमि अहं यज्ञं करोमि इदानीं चेत् किम् इति चिन्तयामि अहं बहु दानं करोमि मम सदृशदानं कः करोति अहं प्रतिवर्षम् एतावत् अहं ददामि अथवा अन्नदानं करोमि वस्त्रदानं करोमि भूमिदानं करोमि गृहाणि निर्माय दास्यामि धनं ददामि एवं भिन्नभिन्नरीत्या अहं दानं कुर्वन्नस्मि दास्यामि दानं करोमि मोदिष्ये एवं स्वयमेव सः विचिन्त्य आनन्दम् अनुभवति एकत्र एवम् उपविश्य अहं धनवान् अस्मि अहं श्रेष्ठी अस्मि अहम् अस्मिन् कुटुम्बे जन्म प्राप्तवान् मम कुटुम्ब प्राधान्यं महिमा एवं सर्वमस्ति मम सदृशः अन्यः अस्मिन् लोके अस्ति अहं यथेष्टं दानं करिष्यामि मम चारिटी बहुविध संस्थाः सन्ति अहमेव तत्सर्वं चालयामि इत्यादि विचिन्त्य सः आनन्दम् अनुभवति इति अज्ञानविमोहिताः अज्ञानेन मोहयुक्ताः जीवन्ति एवमेव तेषां जीवनं भवति तेषां जीवने तेषां समयव्यापनं कथं करोति इत्येव अत्र सम्यक् दत्तमस्ति कदाचित् तस्य मनसि तस्य धनविषये एव चिन्तनं भवति एतावत् मम बैंक डेपोसिट् मध्ये अस्ति वयं सर्वेपि एवमेव खलु वयमपि मध्ये मध्ये विचारयामः किल कति रूप्यकाणि अभवन् इदानीं कति लक्षरूप्यकाणि कति कोटिरूप्यकाणि सन्ति मया सम्पादितं मम एव धनं कियत् अस्ति तत्र गणनां कुर्वन्तः तस्मिन् विषये विचिन्त्य तत्र वर्धमानमभवत् चेत् तद् दृष्ट्वा सर्वं केचन समयव्यापनं कुर्वन्ति अन्ये केचन किं कुर्वन्ति
अहम् अस्मिन् कुटुम्बे जन्म प्राप्तवान्। तत् कदा वयम् अवगन्तुं शक्नुमः? यदा अन्यैः सह सम्भाषणं करोति तदा सः वदति, अहम् अपि अस्मिन् कुटुम्बे एव जन्म प्राप्तवान्, मम कुटुम्बनाम तत्र योजयति सः। तस्मिन् विषये अन्य कोऽपि विषयः नास्ति दुरभिमानार्थम्। तस्मात् कुटुम्बमहिमाम् उक्त्वा केचन अधुनातनकाले वयं बहूनि एतादृशानि कार्याणि द्रष्टुं शक्नुमः। केचन अस्मिन् मते अहं जन्म प्राप्तवान् इति तत्र तेषाम् अभिमानः, अथवा अस्यां जात्याम् अहं जन्म प्राप्तवान् इति अभिमानः। तस्य अत्यन्त मूलरूपमेव अत्र उक्तमस्ति, कुटुम्बम्। अहमस्मिन् कुटुम्बे जन्म प्राप्तवान् इति। अथवा मम हस्ते अमेरिकन् पास्पोर्ट् अस्ति इति केचन उपविश्य आनन्दम् अनुभवन्ति। तत् न प्राप्तं ते ग्रीन् कार्ड् अस्ति इति आनन्दम् अनुभवन्ति। तदपि नास्ति, केचन अहं 5-6 वर्षाणां विसा प्राप्तवान् अस्मि, अथवा 20 वर्षाणां विसा अस्ति। एवमेव भिन्नभिन्नरीत्या अहम् आढ्यः इति स्वयमेव उपविश्य विचिन्त्य सन्तोषम् अनुभवन्ति केचन। अनन्तरं मध्ये मध्ये कीदृशचिन्तनम् आगच्छति इत्यपि सूचयति। कः अन्यः अस्ति मया सदृशः, मम सदृशः अन्यः कः अस्मिन् लोके अस्ति? अहमेव अत्र प्राप्तवान् एव इति, अन्यः कोऽपि नास्ति इति अन्ते सः स्वयम् उत्तरं प्राप्नोति। सर्वमपि अहमेव आढ्यः, मम कुलमेव अत्यन्तम् उत्तमं कुलमस्ति, मम सदृशः अन्यः कः अस्ति? एतादृशचिन्तनानि एकरीत्या भवन्ति। अन्यत्र किं भवति? अहं प्रतिवर्षम् एतादृशपूजां कारयामि, अहं मन्दिरं प्रति अथवा चर्च् प्रति अथवा मस्जिद् प्रति सर्वम् अहम् एतावत् धनं दत्तवान् अस्मि, मम धनेन एव तत्र भगवतः यद् मूलविग्रहमस्ति अथवा गोपुरमस्ति तस्य निर्माणं कृतवन्तः सन्ति। केचन तत्र नामानि अपि लिखित्वा स्थापयन्ति। तत्रापि तेषाम् अभिमानः। तादृशरीत्या अहं सोमयागं कारयामि, अहम् अन्ययागं कारितवान्, मया एव एतत् सर्वं कर्तुं शक्यते, मम प्रभावेन एव एतादृशानि कार्याणि सर्वाणि चलन्ति इत्यादि अन्ये केचन आढ्यत्वम् अनुभवन्ति। अथवा अहम् उन्नतकुले जन्म प्राप्तवान्, अहम् एतादृशजात्यां बहुधा इदानीमपि वयं द्रष्टुं शक्नुमः, स अनावश्यकरीत्या प्रकटयन्ति, अहम् अत्र जन्म प्राप्तवान्, अहम् एव मम नाम अपि नामान्ते जातिमपि स्थापयन्ति, अहम् एतादृशप्रसिद्धः अस्मि इति स्वयं मोदिष्ये। एवं ते आनन्दम् अनुभवन्ति। अज्ञानविमोहिताः ते सर्वे कीदृशाः इति वदन्ति? अज्ञानेन मोहयुक्ताः। एवमेव तेषां जीवनम् अग्रे चलति। पश्यतु, 16 अध्यायः यदा आरब्धः तदा आरभ्य 16, 17, 18 अत्र 3 अध्यायेषु अत्यन्तसामान्यरीत्या प्रतिदिनं वयं कथं चिन्तयामः, कथं कुर्मः, तादृशानि कार्याणि अधुना वदन्तः सन्ति। वयं 2य अध्याये अथवा 3य अध्याये सर्वं पश्यामः चेत् 1 अध्यायतः 9 अध्यायपर्यन्तं
किञ्चित् किञ्चित् तत्त्वचिन्तनस्य विषये उपरि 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 चिन्तनं चलति स्म। नवमाध्यायतः वयं पश्यामः चेत् तत्त्वचिन्तनस्य आधारः अस्ति सर्वत्र, तदापि ततः किञ्चित् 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 सामान्यजीवनं प्रति आनयति। यदा गीतां समापयति तस्मिन् सन्दर्भे समग्रं किं वयं कर्तुं शक्नुमः तत्सर्वं सम्यक् बोधयन्तः सन्ति। इदानीम् एतत् सर्वं पश्यतु, अस्माकं जीवने प्रतिदिनं वयमपि एवमेव समयव्यापनं कुर्मः। किं किम्? आढ्योऽभिजानवानस्मि कोऽन्योऽस्ति सदृशो मया, यक्ष्ये दास्यामि मोदिष्ये मोदिष्य इत्यज्ञानविमोहिताः। एवमेव सामान्यजनानां जीवनम् अग्रे चलति इति वदति। अहं धनवान् अस्मि, धनी अस्मि, उन्नतकुलजातः अहं, मम समानः अन्यः कः अस्ति, अहं बहुविध दान धर्मादिकार्याणि अहं कुर्वन्नस्मि, एवं सर्वं सः स्वयं विचिन्त्य उपविशति। एते सर्वे अज्ञानविमोहिताः एव इति वदति। अग्रिमश्लोकस्यापि अर्थः एतेन सह पठनीयः, तस्मात् तदपि वयं पश्यामः। इदानीं भवतु, वयं एतस्य अन्वयः कथं भवति? आढ्योऽहम् अभिजनवान्, आढ्योऽहमभिजनवान् अस्मि, मया सदृशः अन्यः कः अस्ति, यक्ष्ये दास्यामि मोदिष्ये इति अज्ञानविमोहिताः इति अन्वयः। सामान्यः अर्थः अस्माकं भाषायां वयं लिखित्वा स्थापयामः चेत् किं भवति? अहं धनवान् अस्मि, बृहत् कुटुम्बयुक्तः अस्मि, अन्यः कः भवितुमर्हति मत्सदृशः? अहं यज्ञं करोमि, दानं करोमि, आनन्दमनुभवामि इति अज्ञानेन मोहिताः भवन्ति। शङ्करभाष्ये भगवत्पादैः किमुक्तम् इति पश्यामः। आढ्यो धनेन इति तत्रापि अर्थः दत्तः अस्ति। तस्मादेव वयमपि तादृशरीत्या चिन्तनं कृतवन्तः। आढ्यो इत्युक्ते धनेन आढ्यः इति। अभिजनवान् सप्तपुरुषं श्रोत्रियत्वादिसम्पन्नः तेनापि इत्युक्ते श्रोत्रियत्वेन इति एकं तु धनवान् इति उक्तवान्, अनन्तरम् उन्नतवंशपरम्परा इत्युक्ते वेदज्ञानां परम्परायां सप्त जनरेशन् इति वयं वदामः किल, तत्सर्वं सम्पन्नमेव इति। तस्मात् अहमपि तत्रैव जन्म प्राप्तवान् इति। इत्युक्ते आढ्यो धनेन अभिजनवान् सप्त पुरुषं श्रोत्रियत्वादिसम्पन्नः तेन अपि मम तुल्यः अस्ति कश्चित्, मम तुल्यः अन्यः कः अस्ति, कः अन्यः अस्ति सदृशः तुल्यो मया, किं च यक्ष्ये, यक्ष्ये इत्युक्ते यागेन अपि अन्यान् अभिभविष्यामि, दास्यामि नडादिभ्यो मोदिष्ये हर्षं च अतिशयं प्राप्स्यामि। अत्र पूर्वं केषां कृते ददाति स्म? नटादीनाम्। इदानीमपि अस्ति किल, ये
नटाः सन्ति, प्रसिद्धाः सन्ति, नट्यः भवन्ति, तेषां कृते दत्त्वा प्रशस्तिं प्राप्तुम् इच्छन्ति। वयं प्रतिदिनम् एतत् सर्वं वयं समाजे द्रष्टुं शक्नुमः। किन्तु तत् दृष्ट्वा अस्माभिः न उपवेष्टव्यम्। अस्माकं जीवने एवम् अस्ति वा? वयमपि केषां कृते दास्यामः? अस्माभिः दानं करणीयं, किन्तु केषां कृते दानं वयं कुर्मः? येषां धनमस्ति, ये समाजे प्रसिद्धाः सन्ति, तादृशानां कृते एव वयं पुनः दद्मः। ये नटाः सन्ति तादृशानां कृते दद्मः। किमर्थं तादृशानां कृते ददाति? तादृशानां कृते ददाति चेत् आनन्दः भवति। भवन्तः चिन्तयन्तु, भवतां प्रदेशे तत्र प्रसिद्धः एकः, तम् आहूय तस्य सम्माननकार्यक्रमं कारयन्ति। वस्तुतया दानं केषां कृते करणीयं? येषां कृते नास्ति तेषां कृते दातव्यं। किन्तु तेषां कृते ददाति चेत् प्रसिद्धिः भवति वा? तेषां कृते वयं दद्मः चेत् कोऽपि प्रसिद्धिः न भवति। ते अपि धन्यवादः इति वक्तुं ते अपि न जानन्ति, ते न वदन्ति अपि। वस्तुतया तादृशेषु स्थानेषु एव दानं करणीयम्। दानं कृत्वा दत्त्वा ततः धन्यवादसमर्पणमपि अस्माभिः न स्वीकरणीयम्। वयं साधारणतया वदामः खलु, दक्षिणहस्तेन वयं दद्मः चेत् वामहस्तः न ज्ञातव्यः। तादृशरीत्या एव दानं करणीयं। किन्तु अधुनातनकाले कथं जनाः कुर्वन्ति? अत्यन्तं प्रसिद्धान् धनिकान् आढ्यान् तादृशान् जनान् आहूय तेषां कृते सम्माननकार्यक्रमं कुर्वन्ति। तदपि कथं? सर्वान् जनान् आहूय एक बृहत् सम्मेलनं कारयित्वा तत्र एव ते दास्यन्ति। तदा किं भवति? ते प्रसिद्धाः भवन्ति, तत्र ते मोदिष्यन्ते, तत्र ते आनन्दम् अनुभवन्ति इति भगवान् अत्र वदति। मोदिष्ये हर्षं च अतिशयं प्राप्स्यामि इति। एवम् अज्ञानविमोहिताः विविधम् अविवेकभावम् आपन्नाः। एते सर्वे एतादृशानि कार्याणि वयं सर्वे किमर्थं कुर्मः? स्वयं स्वस्य धनविषये विचिन्त्य गणनां कुर्वन्तः, मम हस्ते अथवा मम वित्तकोशे एतावत् धनमस्ति इति विचिन्त्य केचन प्रातःकालतः चिन्तयन्तः भवन्ति, तत्र आनन्दम् अनुभवन्ति। अन्ये केचन किं? स्वकुटुम्बमहिमां विचिन्त्य, कुलमहिमां विचिन्त्य, अस्मिन् कुले स्वातन्त्र्य आन्दोलनं यैः कृतम्, अहं तस्मिन् कुले, तत्र अमेरिकायां चेत् वाशिङ्ग्टन् कुले अहं जन्म प्राप्तवान् इति चिन्तयन्ति। भारते चेत् गान्धीकुले अहं जन्म प्राप्तवान् इति चिन्तयित्वा केचन स्वस्य नाम पृष्ठतः तेषां कुटुम्बनाम अपि स्थापयन्तः सर्वत्र तद् आवश्यकम् इति। प्रतिदिनं वयं पत्रिकां स्वीकृत्य पठामः चेत् वयम् अवगन्तुं शक्नुमः जनाः कथं तादृशकार्याणां पृष्ठतः अटन्तः सन्ति इति वयं ज्ञातुं शक्नुमः। अथवा एतादृशयागं कृतवन्तः, तस्मिन् कुटुम्बे अहं जन्म प्राप्तवान्, 7 जनरेशन् कृते तस्य प्रसिद्धिः तिष्ठति इत्यादि तेषां चिन्तनं भवति। तत्र तेषाम् आनन्दः। अन्ये केचन किं कुर्वन्ति? महामहाजनान् आहूय, इत्युक्ते नटादि ये प्रसिद्धाः सन्ति तान् आहूय, अथवा मन्त्रिणः भवन्ति किल अधुनातनकाले, अथवा पॉलिटिक्स् मध्ये राजनीतिकार्येषु ये व्यापृताः सन्ति, तादृश प्रसिद्धान् जनान् आहूय तेषां सम्माननं कुर्वन्ति। अनन्तरं
തത്ര സർവത്ര ആനന്ദേന ഉപവിശന്തി തേ ഏതേ സർവേ അജ്ഞാന വിമോഹിതാഃ ഏതാദൃശ ചിന്തനാനി അസ്മാകം അന്തഃകരണേ കിമർത്ഥം ഭവതി ഇതി വദതി അനേക ചിത്തവിഭ്രാന്തി ഏവ ഏതസ്യ കാരണം ഇതി വദതി. അഗ്രിമശ്ലോകം പശ്യാമः. ഭാഷ്യേऽपि एतावदेव वदति, अन्यत् किमपि तत्र विशेषेण न उक्तं. किन्तु वयं पुनः पुनः पठामः चेत् तत्र एकैकपदस्यापि प्रयोजनं किम् अस्ति, वयं स्वयं कथं चिन्तयामः, अस्मान् परितः ये तिष्ठन्ति तेषां चिन्तनानि कीदृशानि भवन्ति, एतत् सर्वम् अपि वयम् अत्र द्रष्टुं शक्नुमः. अग्रिमः श्लोकः. अनेकचित्तविभ्रान्ता मोहजालसमावृताः प्रसक्ताः कामभोगेषु पतन्ति नरके अशुचौ. अनेकचित्तविभ्रान्ताः मोहजालसमावृताः प्रसक्ताः कामभोगेषु पतन्ति नरके अशुचौ. पतन्ति नरके शुचौ. अशुचौ इति अकारः अर्ध अकारस्य उच्चारणमेव भवेत्. तत्र भवन्तः अपि पठित्वा पश्यन्तु. अनेकचित्तविभ्रान्ता मोहजालसमावृताः प्रसक्ताः कामभोगेषु पतन्ति नरके शुचौ. अപ്പോ अन्यजनानां विषये अग्रे यद् वदति अनेकचित्तविभ्रान्ताः पदच्छेदः. अनेकचित्तविभ्रान्ताः मोहजालसमावृताः प्रसक्ताः कामभोगेषु पतन्ति नरके अशुचौ. के नरके पतन्ति, केषाम् अन्तरङ्गे सदा सर्वदा अपि दुःखं भवति, अथवा दुःखमय लोके ते कथं पतन्ति इति अग्रे वदन्ति. अनेकचित्तविभ्रान्ताः विविधप्रकारेण भ्रमयुक्त चित्ताः. अस्माकं सर्वेषाम् एतादृशानि कार्याणि कुत्र चलन्ति? मनसि एव किल. एतत् सर्वम् अहं धनवान् अस्मि, अहम् आढ्यः अस्मि, अहम् अस्मिन् कुले उत्पन्नः अस्मि, अहं दानं कृतवान्, अहं यज्ञं कृतवान् इत्यादि सर्वविधचिन्तनानि अस्माकम् अन्तःकरणे एव चलन्ति. वयं चिन्तयामः लोके सर्वे तदेव चिन्तयन्तः सन्ति इति चिन्तयामः, किन्तु केऽपि तत् चिन्तयन्ति वा अन्यस्य विषये? न. ते एकवारं वदन्ति, भाषणसमये एकवारं प्रकटयन्ति, अनन्तरं ते तेषां कार्यं दृष्ट्वा गच्छन्ति. किन्तु यः करोति तस्य अन्तरङ्गे भिन्नभिन्नरीत्या तस्य मनः एवं चिन्तनानि कुर्वन्तः भवन्ति. अनेकचित्तविभ्रान्ताः विविधप्रकारेण भ्रमयुक्तचित्ताः. भ्रमः एव अस्माकम् अन्तरङ्गे विविधप्रकारेण, एकप्रकारेण न. कानिचन कार्याणि गतश्लोके सूचितवन्तः. अहं धनवान् अस्मि इति, अथवा अहं प्रसिद्धः अस्मि इति, अहं श्रेष्ठः अस्मि इति, अहम् अस्मिन् कुले जन्म प्राप्तवान् इति. एवं भिन्नभिन्नरीत्या अहं धनं बहु ददामि, अहं दानं करोमि इत्यादि बहुविधचिन्तनानि कुर्वन्तः विविधप्रकारेण भ्रमयुक्तचित्ताः मोहजालसमावृताः. मोहः इति जालेन समावृताः भवन्ति ते.
तेषाम् आच्छादनं सम्पूर्णतया तेषां व्यक्तित्वस्य उपरि अन्ये एक आच्छादनं भवति। किं तद्? एतादृश चिन्तनानि। तस्मात् किं भवति? तेषां मुखतः कानि वाक्यानि आगच्छन्ति, अन्यैः सह यदा व्यवहारं करोति, एतत् सर्वं ते प्रकटयन्ति। अहम् अस्मिन् कुले उत्पन्नः, अहम् आढ्यः अस्मि, अहं धनवान् अस्मि इत्यादि कार्याणि अज्ञानेन इति विचिन्त्य सम्भाषणमध्ये व्यवहारमध्ये आनेतुं प्रयत्नं कुर्वन्ति। अनन्तरं तत्र एक आनन्दम् अनुभवन्ति। एतत् शृणोति चेत् अन्येषां कोऽपि आनन्दः भवति वा? किमपि न भवति। अहं धनवान् अस्मि, अहं धनी अस्मि इति वदति चेत् यः शृणोति तस्य मनसि आनन्दः भवति वा? किमपि न भवति। किन्तु वयं चिन्तयामः अस्माकम् अन्तरङ्गे तेन किञ्चित् आनन्दः भवति। प्रसक्ताः, अत्यन्त आसक्ताः कामभोगेषु विषयभोगे पतन्ति। ते एतादृशरीत्या कृत्वा कृत्वा अस्मिन्नेव लोके विषयभोगेषु ते पतन्ति। ते तत्रैव अवतरन्ति इत्यर्थः। स्वयमेव तत्र ते लयं प्राप्नुवन्ति। स्वस्य मुखतः एव एतादृशवाक्यानि आगच्छन्ति, स्वस्य अन्तरङ्गे एव एतादृशचिन्तनानि भवन्ति। एतत् सर्वं कृत्वा अन्ततो गत्वा अशुचौ अपवित्रं नरकं नरके ते पतन्ति इत्यर्थः। तेषां पतनं कुत्र भवति? पतन्ति नरके अशुचौ इति अस्ति। अनेकविध सम्भ्रमाः, मोहाः, तस्य जाले ते जीवनं कुर्वन्ति इति कारणेन कामविषय भोगेषु, भोगविषयेषु, काम आसक्तिमध्ये ते मग्नाः भूत्वा अनेकविधचित्तविभ्रान्तिः तेषां भवति। तादृशरीत्या ते समग्रं जीवनं नरके एव जीवनं कुर्वन्ति इति तत्र सामान्यः अर्थः। अन्वयः अनेकचित्तविभ्रान्ताः, अत्र प्रिण्टिङ्ग् दोषाः सन्ति, अनेकचित्त इति सर्वम् आगतमस्ति, भवन्तः अवगच्छन्ति। उपरि अनेकचित्तविभ्रान्ताः इत्येव लिखितमस्ति। मोहजालसमावृताः, कामभोगेषु प्रसक्ताः, अशुचौ नरके पतन्ति इति तस्य अन्वयः। सामान्यः अर्थः ये च विभिन्नप्रकारेण, नकारमस्ति तत्र, तत्र भिन्नभिन्नप्रकारेण भार अथवा भययुक्ताः, विभ्रान्ताः, भ्रम, तत्र ऋ इति उपरि गच्छति लेखनसमये, अथवा भ्र इति लेखनीयं, भरम इति टैपिङ्ग् मध्ये अभवत्। भ्रमयुक्ताः, ये च विभिन्नप्रकारेण भ्रमयुक्ताः भवन्ति, ते मोहः इति जाले ते आवृताः भवन्ति। विषयभोगेषु ये च आसक्ताः भवन्ति, अपवित्रनरके ते पतन्ति। पश्यतु, स्पष्टतया भगवान् अस्माकं कृते विवरणसहितं ददाति, उदाहरणसहितं ददाति, कथं वयं दुःखिताः भवामः, कथं वयं नरकेषु, अशुच नरकेषु वयं कथं वासं कुर्मः। अस्माकम् अन्तरङ्गे एव सर्वविधचिन्तनानि आगच्छन्ति। वयं चिन्तयामः
एतत् सर्वं सुखकरमस्ति, आढ्यः अथवा धनवान् अथवा अस्मिन् कुले उत्पन्नः अथवा अहम् एतत् सर्वं करोमि, अहं बहूनां जनानां सम्माननकार्यक्रमम् अहं कारयामि इत्यादि चिन्तनानि, एतेन सर्वम् अहं सन्तुष्टः भवामि इति चिन्तनं कुर्वन्तः वयमेव एतादृशानि कार्याणि कुर्वन्तः अन्तरङ्गे आनन्दम् अनुभवामि इति विचिन्त्य तत्र गत्वा पतन्ति। प्रतिकार्यं वयं अस्मिन् लोके अथवा विषय भोगः अस्ति किल, तत्र आसक्ताः भवन्ति। एतदेकमेकं करोति चेदपि पर्याप्तम् इति न भवति, इतोपि करणीयम्, इतोपि प्रसिद्धिः प्राप्तव्या, तस्य आनन्दः प्राप्तव्यः इति विचिन्त्य वयं पुनः पुनः एतादृशानि कार्याणि कुर्वन्तः भवामः। तत्र सन्तोषः इति चिन्तयामः। किन्तु यदा मनसि एतादृशकार्याणि संस्थाप्य चिन्तनानि भवन्ति, अन्य ब्रह्मचिन्तननिमित्तं वा कोऽहम् इति चिन्तननिमित्तं वा, मम यद् शाश्वतरूपेण सदा सर्वदा प्रकाशरूपेण ज्ञानरूपेण आनन्दरूपेण अन्तरङ्गे यदस्ति आत्मा इति, तस्य विषये चिन्तनार्थम् अस्माकं समयः एव न भवति। तादृशचिन्तनमेव न आगच्छति। सर्वदा चिन्तनस्य आरम्भं कुर्मः चेत् किं भवति? प्रथमतया किम् आगच्छति? धनं। मम वित्तकोशे कति रूप्यकाणि सन्ति, मम इति कियत् अस्ति। वस्तुतया वयं किञ्चित् समयम् उपविश्य चिन्तयामः चेत् अवगन्तुं शक्नुमः, ह्यः एतत् सर्वं कस्य धनमासीत्, श्वः एतत् सर्वं कस्य भविष्यति। मध्ये एककाले एतत् मम इति विचिन्त्य किमर्थम् एतावत् दुरभिमानं वयम् अनुभवामः? कुटुम्बस्य विषये अपि तदेव। अहम् अत्र एव आसं वा? गतजन्मनि अहं कस्मिन् कुले आसम्? अग्रिमजन्मनि अहं मनुष्यजन्म एव प्राप्नोमि वा इति कः जानाति? सामान्यतया 100 वर्षाणाम् अथवा 80 वर्षाणाम् एककालः एव। तत्र बहुकालः बाल्ये अभवत्, अनन्तरम् अर्धं यावत् निद्रायां भवति, एवं सर्वं गच्छति एव स्वाभाविकरीत्या। अनन्तरं विद्यमान स्वल्पसन्दर्भे समये आत्मविचारः करणीयः खलु। तत् विना तस्मिन् सन्दर्भे अपि अहं तदस्मि एतदस्मि, अहं धनवान् अस्मि, अहम् आढ्यः अस्मि, अहं प्रसिद्धः अस्मि, इतोपि प्रसिद्धिं प्राप्तुं नट अथवा महाजनान् आहूय, प्रसिद्धान् जनान् आहूय तेषां सम्माननकार्यं सर्वं कारयित्वा अहं प्रसिद्धः अस्मि इति सर्वत्र बृहत् बृहत् भित्तिपत्राणि वयं संस्थापयामः। स्वस्य विषये एवमेव विचिन्त्य कालः गच्छति चेत् किं भवति? विभिन्नप्रकारेण भ्रमलोके वयं जीवनं कुर्मः इति कारणेन मोहजाले वयं पतिताः भवामः, तेन आवृताः भवामः। विषयभोगेषु ये च आसक्ताः भवन्ति ते सर्वे अपि अन्ततो गत्वा अपवित्रनरके एव सम्पूर्णदुःखमय कार्ये एव अस्माकं पतनं भवन्ति इति स्पष्टतया भगवान् उक्त्वा बोधयति। तदेव भाष्ये किमुक्तम् इति पश्यामः। आत्मसम्भाविताः सर्वगुणविशिष्टतया आत्मना एव सम्भाविताः। आत्मसम्भाविताः इत्युक्ते अन्तरङ्गे एव एतादृश सर्वविधचिन्तनानि अभवन् किल। सर्वगुणविशिष्टतया आत्मना एव सम्भाविताः, आत्मसम्भाविताः। न साधुभिः
സ്തബ്ധാഹ അപ്രണതാത്മനോ ആത്മാനോ ധനമാന മതാന്വിത ധനനിമിത്തോ മാനമതച്ച താഭ്യാം ധനമാനമതാഭ്യാം അന്വിതാഹ യജന്തെ നാമയജ്ഞൈഃ നാമമാത്രൈഃ യജ്ഞൈഃ തേ ദംഭേന ധർമ്മദ്വചിതയാ അവിധപൂർവകം വിധിവിഹിതാംഗേതി കർത്തവ്യ താരഹിതം ഇത്യുക്തെ യത് കരണീയം താദൃശരീത്യാ ന സർവഗുണസമ്പന്നഃ ഇതി സ്വയമേവ അംഗീകൃത്യ സജ്ജനാഃ അംഗീകുർവന്തി വാ ന വാ ഇതി ന ജാനന്തി തേ സർവേ ഏഷഃ ധിക്കാരി ഇതി വദന്തി തഥാപി വിനയം വിനയഃ ഇതി ഏക ഗുണഃ ഏവ തസ്യ സമീപേ കുत्रापि न भवति अहं धनी अस्मि अहम् अधिकारी अस्मि अहम् एतस्य स्थानस्य सम्पूर्ण राजा अहमेव अत्र अस्मि इत्यादि चिन्तनानि यदा करोति तस्य समीपे ये ये जनाः सन्ति ते सर्वे किं चिन्तयन्ति कीदृश अहङ्कारः एतस्य इत्येव चिन्तयन्ति विनयः एव नास्ति इति तस्य व्यवहारतः सर्वे अवगच्छन्ति गर्वः औद्धत्यं वित्तकारणेन एतत् सर्वम् अस्ति इति कारणेन तत्र ते उन्मत्ताः भवन्ति तेषां बोधः एव न भवति मम एतत् सर्वमस्ति इति अनन्तरं यज्ञम् इति नाम्नि ते केवलं नाम एव यज्ञम् इति अस्ति किन्तु तेषां करणं कथं सर्वत्र प्रकटनानि दत्त्वा आर्भाडेन मिथ्याधर्मनाट्यरूपेण यागादिकं ते कुर्वन्ति किन्तु निश्चित अनुष्ठानानि करणीयानि तत्र तदर्थमेव यागाः तत्सर्वं न कुर्वन्ति क्रमविरुद्धं ते प्रसिद्धिं प्राप्तुं तस्य पृष्ठतः गच्छन्ति किं कार्यं करणीयं तद् न करोति इत्यर्थः तादृशरूपेण एव कथं तेषां चिन्तनकारणेन अन्तरङ्गे तेषाम् अहम् आढ्यः अहं धनी अहं प्रसिद्धः अहं यज्ञादिकं करोमि इत्यादि अन्तरङ्गे सदा सर्वदा चिन्तयति तेन कारणेन स्वभावे कीदृशवैचित्र्याणि आगच्छन्ति दम्भः भवति गर्वः भवति अनन्तरं वाक्येषु व्यवहारे विनयः एव न भवति अनन्तरं यज्ञादिकं प्रसिद्धिनिमित्तं करोति इति कारणेन तस्य पृष्ठतः एव सः पलायनं करोति इति कारणेन कथं करणीयं कथं निष्ठया करणीयं तत्सर्वं न करोति प्रसिद्धिपृष्ठतः एव सदा सर्वदा तस्य चिन्तनं भवति इति कारणेन सर्वं विपरीतरूपेण एव गच्छन्ति इति भगवान् कथम् अस्माकम् अन्तरङ्गे तादृशानि कीदृशानि चिन्तनानि भवन्ति तेन कारणेन क्रियमाणानि कार्याणि कथं विपरीतरूपेण गच्छन्ति तत्र विपरीतरूपेण करोति इति कारणेन एव वयं दुःखे पतामः नरकलोके वयं पतामः इति स्पष्टतया सोपानशः विवरणं कृत्वा ददाति अग्रिमं श्लोकमपि वयं पठामः इति चिन्तयामि महोदय महोदय षोडश श्लोकस्य भाष्ये तत् नास्ति प्रायः अग्रिमश्लोकस्य भाष्ये भाष्ये इदानीं भवता उक्तं वा प्रायः षोडशश्लोकस्य भाष्यं पठनीयमिति किल उत्तमं पठामः अनेकचित्तविभ्रान्ताः मोहजालसमावृताः प्रसक्ता कामभोगेषु पतन्ति नरके अशुचौ
तस्य भाष्ये कथं वदति इत्युक्ते अनेकचित्तविभ्रान्ताः उक्तप्रकारैः अनेकैः चित्तैः विविधं भ्रान्ताः। एक स्टेप् अधिकं वयम् अवगन्तुं शक्नुमः। अस्माकम् अन्तरङ्गे एतादृशचिन्तनानि सन्ति इति कारणेन अनेकचित्तविभ्रान्ताः। कथं गतश्लोके उक्तवान् किल, आढ्यः कुले महिमा भिन्नभिन्नविषयेषु दानं करोमि। तादृशचित्तविभ्रान्ताः उक्तप्रकारैः अनेकचित्तविभ्रान्ताः अनेकैः चित्तैः विविधं भ्रान्ताः अनेकचित्तविभ्रान्ताः। तेन किं भवति? मोहजालसमावृताः। तेन कुत्र ते पतिताः भवन्ति? मोहः, अविवेकः, अज्ञानं, तदेव जालः किल। जालः इत्युक्ते नेट्। तादृशे एक जाले ते पतिताः भवन्ति। ततः रक्षां प्राप्तुं न शक्नुवन्ति। ते द्रष्टुं शक्नुवन्ति आवश्यकं चेत् बहिः, किन्तु ततः ते गन्तुं न शक्नुवन्ति। स्वयमेव जालनिर्माणं कृतवन्तः। तस्मिन् जाले किं किम् अस्ति? मोहः, अविवेकः, अज्ञानं, तदेव तस्य तन्तुः। तेनैव जालनिर्माणं कृतमस्ति। तत्र एव तेनैव तेषाम् आवरणम् अभवत्। इव आवरणात्मकत्वात् तेन समावृताः प्रसक्ताः कामभोगेषु तत्र एव निषण्णाः सन्तः तेन उपचितकल्मषाः पतन्ति नरके अशुचौ वैतरण्यादौ। वैतरणी इति एकः नरकः। तादृश भिन्नभिन्नकुम्भीभागः, भिन्नभिन्ननरकाणां नामानि भवन्ति कर्मानुसृतं। तादृश एकैकस्थानेषु अशुचस्थानेषु स्वयं गत्वा पतन्ति इति भाष्यार्थः दत्तः। कारणं किं? चित्तविभ्रान्ति कारणेन। इत्युक्ते मोहः। अन्यत् किं किं तत्र उक्तमस्ति? तस्य तन्तुरूपेण किं किं भवति? अज्ञानम्, अविवेकः, मोहः इत्यादि विवेचनसामर्थ्यस्य नष्टः भवति। विवेकराहित्यम् इति तत्र भवति। विवेकराहित्येन विवेकरूपेण चिन्तनं न भवति इति कारणेन जालनिर्माणं स्वयमेव कृत्वा तेनैव आवरणं कृत्वा कामविषयभोगेषु व्यापृताः भवन्ति। तत्र तत्र ते निमग्नाः भवन्ति। ततः पापकर्माणाम् उत्पादनं भवति किल। तत्र मोहकारणेन तस्मिन् जाले पतितः इति कारणेन, अविवेककारणेन सः अन्यत् किमपि अवगन्तुं न शक्नोति। तस्मात् तस्य अन्तरङ्गतः तादृशव्यवहारः एव बहिः भवति। सः तदेव करोति। तत्रैव निमग्नः इति कारणेन ततः किं भवति? तादृशकर्मकरणं भवति। तेन किं भवति? पापसञ्चयः भवति। तेन वैतरणी इत्यादि नरकेषु एकैक दुःखमय कार्यं रोगः भवति इति चिन्तयतु। रोगपीडाः, भिन्नभिन्नरोगाः, एकनरकम् इति चिन्तयितुं शक्नुमः खलु। स्वयम् एव एतस्य आगमनं भवति। कथं? न भोक्तव्यं तादृशानि वस्तूनि सर्वं स्वीकृत्य भोजनं करोति। तत्र किं भवति? तेन जिह्वायाः अथवा रुचिः भवति, किन्तु आरोग्यनिमित्तं तत्सर्वं विपरीतं भवति। अथवा सम्भाषणं न वक्तव्यानि तादृशानि वाक्यानि, किन्तु वयं वदामः।
तादृशानि वाक्यानि वदामः चेत् किं भवति, अहमेव जयं प्राप्तवान् इति एकं चिन्तनं भवति। किन्तु वस्तुतया ततः अपि पापसम्पादनमेव भवति। तस्मात् एकैककर्म अपि तादृशरीत्या करोति इति कारणेन तस्य नरकनिर्माणं सः स्वयं कृत्वा तत्र एव अशुचि यत्र अस्ति शुद्धि एव न भवति तादृशनरकेषु, तस्मात् चिन्तनमपि उत्तमरीत्या न भवति इत्यर्थः। तत्र एव सः पतति, तत्र तस्य समापनमपि भवति। एतस्य अन्यविवरणं सर्वं पूर्वं दृष्टवन्तः। तस्मात् अग्रिमश्लोकं केवलं पठामः चेत् पर्याप्तम्। अग्रिमश्लोकस्येव अहं गत शाङ्करभाष्यरूपेण विवरणं कृतवान्। 17 श्लोकः। आत्मसम्भविता स्तब्धा धनमानमदान्विताः यजन्ते नाम यज्ञस्ते यज्ञैस्ते दम्भेन विधिपूर्वकम्। एतेन किं भवति? एतादृशं प्रथमं एतादृशविषयेषु चिन्तनं करोति, अहमत्र अस्मि, अहं धनी अस्मि, ततः किं भवति? तादृशव्यवहारः भवति। तादृशव्यवहारः भवति चेत् किं भवति? यद्यद् कार्यं करणीयं तद् तादृशरीत्या न करोति, भिन्नरीत्या करोति। तेन किं भवति इति अत्र भवति। आत्मसम्भविता स्तब्धा धनमानमदान्विताः यजन्ते नाम यज्ञैस्ते दम्भेन विधिपूर्वकम्। किं करोति सः इत्येव अत्र उक्तवान्। आत्मसम्भविताः स्तब्धाः धनमान धनमानद धनं मानं धनमानमधान्विताः मतं यजन्ते नामयज्ञैः ते दम्भेन अविधिपूर्वकम् इति पदच्छेदः। आत्मसम्भविताः इत्युक्ते स्वयं श्रेष्ठः इति यः चिन्तयति, तदेव वयं 15 श्लोके दृष्टवन्तः खलु। तद् अन्तरङ्गे भवति इति कारणेन स्वयं श्रेष्ठः इति यः चिन्तयति सः स्तब्धाः, इदम् इत्थम् एवं भवेत् इति स्वभावयुक्ताः, धनमानमधान्विताः, धनं तदा मानम् एतयोः महिना ये गर्वम् अनुभवन्ति, एतेन सर्वेण अन्तरङ्गे विद्यमान तादृशचिन्तनानि, ततः सः गर्वम् अनुभवन्ति। यजन्ते ते यज्ञं कुर्वन्ति। किमर्थं? नामयज्ञैः, केवलं नाम्नि तद् यज्ञं भवति। ते दम्भेन ये कुर्वन्ति, आडम्बरयुक्त यज्ञानि ये कुर्वन्ति, अविधिपूर्वकं शास्त्रविधिरहितं भवति तत्सर्वम्। इदानीं यज्ञविषये अपि भवन्तः अवगन्तुं शक्नुवन्ति। बहुत्र यज्ञादिकं कथं कुर्वन्ति? प्रसिद्धिः भवेत्, तत्र यैः न आगन्तव्यं तादृश पोलिटीशियन्स्, तादृश किं वदामि, शुद्धिः एव नास्ति इति जनाः, नटाः, नट्यः, तादृशजनान् सर्वान् तत्र आनीय प्रदर्शयन्ति। किमर्थं? तदा एव प्रसिद्धिः भवति। किन्तु तेषाम् आगमनेन तत्र यत् कार्यं भवितव्यं तद् भवति वा? तत्र अनुष्ठानादिकार्याणि एव सम्यक् भवितव्यम्। एतद् स्वस्य व्यक्तिजीवने अपि तद् बहु प्रधानमस्ति। स्वस्य जीवने केवलं धनविषये अथवा स्वस्य नामविषये, कुलविषये, अथवा अहं प्रसिद्धः इति अहं तत् कृतवान् एतत् कृतवान् इत्यादि विचिन्त्य उपवेशनं न करणीयम्। लोके भवन्तः पश्यन्ति खलु, सर्वे किं किं कुर्वन्तः सन्ति, तस्य पृष्ठतः
न गच्छन्तु एकत्र उपविश्य शान्ततया मुक्ततया अन्तरङ्गे विद्यमान आत्मनः विचारः करणीयः ततः एव वयं स्वशक्तेः उपयोगं कर्तुं शक्नुमः तस्य वर्धनं कर्तुं शक्नुमः शुद्धिः तत्रैव भवति निष्ठया एव सदा सर्वदा शुद्धिः भवति निष्ठापूर्णजीवनं वयं कुर्मः चेत् आरोग्यं वा भवतु अथवा आनन्दः वा भवतु अथवा प्रसिद्धिः वा भवतु एतत् सर्वं स्वाभाविकरीत्या सम्भवति किन्तु तदर्थं केपि प्रयत्नं न कुर्वन्ति सर्वे विपरीतरूपेण एव गच्छन्ति एतस्य आत्मसम्भविता स्तब्धा धनमानमदान्विताः यजन्ते नाम यज्ञैस्ते दम्भेन विधिपूर्वकं किं भवति ते आत्मसम्भविताः अन्वयः स्तब्धाः धनमानमधान्विताः नामयज्ञैः दम्भेन अविधिपूर्वकं यजन्ते इति तस्य अर्थः तात्पर्यं किमस्ति एवं स्वयं श्रेष्ठः इति मन्यमानाः स्तब्धाः तैः सम्पादितधनं मानम् एतयोः महिम्ना स्वात्मानं बृहत् मन्यन्ते तदा च ते दम्भेन यागादिकं कुर्वन्ति परन्तु तत्र शास्त्रविधेः प्राधान्यं न भवति अपि तु स्वस्य महिमा प्रदर्शनम् एव प्रधानं भवति पश्यतु साक्षात् यद् अद्यतनजीवने वयं द्रष्टुं शक्नुमः तदेव उक्त्वा भगवान् अस्मान् बोधयति किन्तु सर्वदापि एतत् बहिः भवति इति विचिन्त्य बहिः एव एवं सर्वम् अस्ति इति न चिन्तनीयं बहिः एवं सर्वं पश्यामः स्वस्य विषये आत्मनः विषये अस्माभिः चिन्तनीयम् अहं मम आत्मनः विषये अहं चिन्तयन् अस्मि वा अहमपि सर्वदा धनविषये प्रसिद्धिविषये अथवा भिन्नभिन्नविषयेषु विचिन्त्य अहङ्कार जाले पतितः अस्मि वा इत्येव विचारः अस्माभिः करणीयः तदर्थमेव वयं गीतां पठामः स्वस्य अवलोकनम् अस्माभिः करणीयं तदा वयं सत्यम् अवगन्तुं शक्नुमः तादृशजीवनं वयं कर्तुं शक्नुमः इत्यर्थः अद्यत्र समापयामः समयः जातः सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्तिः सर्वान् प्रणम्य अद्यतनवर्गम् अत्र उपसंहरामि धन्यवादः धन्यवादः महोदय धन्यवादः महोदय सर्वेषां धन्यवादः धन्यवादः महोदय धन्यवादः पुनर्मिलामः धन्यवादः धन्यवादः महोदय धन्यवादाः शीघ्रं स्वस्थतां कामयामि उत्तमम् उत्तमं धन्यवादः किञ्चित् महोदय सम्यक् जायमानमस्ति किञ्चित् सम्यक् जायमानमस्ति इदानीं पश्यामः अस्तु अस्तु नमो सम्यक् नमः भवेत् शीघ्रम् शीघ्रं ओके नमस्ते नमो नमः नमस्ते नमो नमः नमो नमः धन्यवादः